पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। ध्यानश्लोकाः। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ददामि भगवद्गीते भगद्वेषिणीम् नमोऽस्तुते व्यासविशालबुद्धे पुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनिधि रणनदी कैवर्तक केशवः पाराशर्यवच सरोजवलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जन षट्पदैर्हर पेपीयमानं मुदा भूयाद् भारत पंकजं कलिमल प्रध्वंसिन श्रेयसे मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। अथ गीता महात्म्यम्। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णोपदमवाप्नोति भयशोकविवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति पापानि पूर्वजन्मकृतानि च। मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्बसि स्नानं संसारमलनाशनं। गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिःसृता भारतामृतसर्वस्वं विष्णोर्वक्त्राद्विनिःसृतम्। गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत् एकं शास्त्रं देवकी पुत्र गीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा। अथ ध्यानम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं
लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः सुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरासुरगणा देवाय तस्मै नमः। धन्यवादः। धन्यवादः भगिनी। अस्तु, इदानीं प्रारभामहे। गतसप्ताहपर्यन्तम् अस्माभिः स्वरसन्धिविषये ज्ञानं प्राप्तम्। अद्य अधिकाः जनाः न सन्ति इति कारणात् अहं चिन्तयामि व्यञ्जनसन्धिं न पाठयिष्यामि इति। केवलं पाठस्य पठनमेव करवामहे इति मम चिन्तनं। किं वदन्ति भवन्तः? अस्तु महोदय। अस्तु, तर्हि प्रथमपाठस्य पाठनं करवामः अथवा द्वितीयपाठस्य? प्रथमपाठे किमपि नास्ति, केवलम् उपोद्घातः। द्वितीयपाठं द्वितीयपाठे अस्तु गमिष्यामः। अस्तु, कः पठति? एकैकं वाक्यम् एकैकेन पठनीयम्। तर्हि अल्फाबेटिकली गच्छामः वा? अशोक महोदय, भवान् आरम्भं करोतु। संजय उवाच एतं पाठं सावधानम् उच्चैः पठत। धृतराष्ट्र संजय कुरुक्षेत्रे समवेताः मामकाः पाण्डवाः च किम् अकुर्वत्? उत्तमं। न इदं स्थगयामः। अत्र भवन्तः सर्वे प्रायः द्वितीयसोपाने भवद्भिः पठितं स्यात्, परन्तु केवलं स्मारणार्थं संजय उवाच। अत्र सन्धिः अस्ति वा नास्ति? अस्मिन् अस्ति। अस्माभिः न पठिता है सन्धि। तस्य किं भवेत्? विसर्गलोपः। उत्तमं। This is guess. I mean, since I have not taught you, but just checking if you know it already, then it is okay. Very good. No, I just guessed it. No, it is. अनन्तरं व्यञ्जन संधि अस्ति शिक्षा परीक्षायां। न व्यञ्जन संधि नास्ति, तत्र विसर्ग संधि अस्ति। विग्रह अस्ति संजय। वयम् अग्रे पठिष्यामः। केवलं किं द्योतनार्थम् इंडिकेशन्, दैट्स् ऑल। संजयः उवाच। संजयः किम् अस्ति? तस्य नामपदं। संबोधनं। सुबन्तं। सुबन्तम्। उत्तमं। प्रातिपदिकं किम्? प्रातिपदिकम् इत्युक्ते मूलशब्दः। संजय। संजयः का विभक्ति? किं वचनं? प्रथम एकवचनं। विभक्ति एकवचनम्। उत्तमम्। इदानीं उवाच एषः एतस्य किं परिचयः? लिट् लकार वा? लिट् लकारः धातु। कः धातु? वच धातु। इत्युक्ते भाषणं करोति, वच् वक्ति। लिट् लकारः कः पुरुषः? किं वचनं? प्रथमपुरुषः एकवचनं।
प्रथमपुरुष एकवचनम् उत्तमं तावदेव. I don't want to test your knowledge, just wanted to remind you that please brush up your memories. Okay. यथा अशोक महोदय पठितवान् धृतराष्ट्र संजय, अत्र किमस्ति, एकं चिह्नमस्ति, तस्य अर्थः कः? संजय इति का विभक्ति, किं वचनं? संबोधन प्रथमा एकवचन. हे संजय, कुरुक्षेत्रे समवेतः. समवेतः इत्युक्ते कः शब्दः? तस्य समवेताः प्रथमपुरुषः बहुवचनं पुल्लिङ्गं. सम्यक्. तत् अहं तस्य अर्थं न पृच्छामि. समवेतः इत्युक्ते कः शब्दस्य परिचयः कः? कथम् एषः शब्दः कथम् आगतः अत्र? सम अवेताः. न अवेताः सॉरी. प्रत्यय न तत्र ई धातु अस्ति. ई इत्युक्ते गच्छति. ई एति इति गच्छति. अव एति is go, I mean, and some aveti is to gather together. Okay, so and but it is aveti, ava iti aveti, but here it is ta pratyay. ta pratyay jananti खलु भवन्तः? यथा गम ta pratyय भूतकालम, भूतकालिक प्रत्ययः. यथा गत, नम नत, तथैव ई इत एंड देन सम उपसर्गः, अव उपसर्गः, द्वौ उपसर्गौ, इतः, सम अव इतः. अतः अव तथा इत तत्र गुणसन्धिः भवति. यथा गण प्लस ईशः गणेशः, अव प्लस इतः अवेतः, and samavetah. So gathered, because most of people have read the Bhagavad Gita so many times, they know the meaning of the word but not the grammar, how this word has been composed, what are the roots. So that's why, okay, I am just stressing more, because once you start reading Gita, we must be in a position to understand each and every word. That is our aim. I mean, not to teach Bhagavad Gita, that is for you to understand on your own, but how the word has been formed, what are the different grammatical parameters, that is my aim. Okay. Samavetah. Mamakaha is again a taddit. I don't know whether you have known taddit. Leave it. Tadditanta pratyaya. पांडवः च किम अकुर्वत. अगेन अकुर्वत किम भवति? लङ्लकारः. आत्मनेपदी प्रथम पुरुष बहुवचन. आम. ओके, प्रथम पुरुष बहुवचन आत्मनेपदी. उत्तमम. एंड किम, नाउ व्हाट इज किम? सर्वनाम पदम. सर्वनाम अथवा अव्ययम. अव्ययमपि. प्रश्नार्थकम्. तत् सम्यक्, परन्तु अत्र सी किम् इति तस्य उपयोगद्वयमस्ति. एकं तु अव्ययम्, एकं तु सर्वनामरूपेण. अत्र किम् अस्ति? सर्वनाम अस्ति अथवा अव्ययम् अस्ति? अत्र सर्वनाम अस्ति, तस्य द्वितीया विभक्ति एकवचन नपुंसकलिंगे.
किमित्युक्ते तत् अकुर्वति इति क्रियापदस्य कर्म, अतः द्वितीया विभक्ति एकवचनम्। मकारान्त नपुंसकलिङ्गं। हाँ, मकारान्त द्वितीया एकवचनं, द्वितीया विभक्ति एकवचनम् अकुर्वत्। अग्रे कः पठति? अशोक महोदय अनन्तरं चन्द्रा भगिनी। अल्फाबेटिकली ऐ एम् गोयिङ्ग्, दैट्स् ऑल। सञ्जयः पाण्डवानीकं दृष्ट्वा राजा दुर्योधनः आचार्यम् उपसंगम्य इदं वचनम् अब्रवीत्। अत्र पश्यामः, पाण्डवानीकम् एतत् किमस्ति? पाण्डव आनीकम्। पाण्डवस्य सैन्यं। अनीकम् इत्युक्ते सैन्यं, तत् सम्यक्। पाण्डवस्य पाण्डवानाम् अनीकं। पाण्डवानाम् आनीकं। षष्ठी विभक्ति बहुवचनं। पाण्डवानां षष्ठी बहुवचनं। षष्ठी तत्पुरुष समासः। समासस्य किं समासस्य अनन्तरं पाण्डवानीकम् इति सुबन्धम् अथवा तिङन्तं? सुबन्तं। विभक्ति वचनं? षष्ठी विभक्ति बहुवचनं। षष्ठी बहुवचनं न, पाण्डवानीक इति नपुंसकलिङ्गं वा एकवचनं? नपुंसकलिङ्गं विभक्ति एकवचनं। द्वितीया विभक्ति नपुंसकलिङ्गं प्रथमा एकवचनं वा? द्वितीया एकवचनं। किमर्थं द्वितीया एकवचनं? द्वितीया कं दृष्ट्वा, पाण्डवानीकं दृष्ट्वा, किं दृष्ट्वा, दृशधातोः कर्म। पाण्डवानीकं दृष्ट्वा, आफ्टर सीइंग द आर्मी ऑफ द आर्मी पांडवास। ओके, पांडवानीकं दृष्ट्वा राजा दुर्योधनः आचार्यम् उपसंगम्य। आचार्यम् ल्यबन्तपदं। हाँ, ल्यबन्तम् उपसंगम प्लस ल्यप, उपसंगम्य इज तस्य समीपं गत्वा इति अर्थः। आचार्यम् उपसंगम्य। गम धातु सकर्मकः अस्ति, अतः आचार्य शब्दस्य कर्म भवति, कर्मकारकं। तस्य समीपं गत्वा, आचार्यस्य समीपं गत्वा उपसंगम्य। उप इत्युक्ते समीपे। इदं वचनम् अब्रवीत्। अब्रवीत् कः धातु? लङ्लकारं। एकवचनम्। ओके, सो ऐ मीन् मम किं इच्छा यत् भवन्तः सर्वे एतादृशं पठन्तु इति। Every time I will not ask what is the grammar and all that, but when you read, please kindly at the back of your mind try to understand how this word has been formed, what are the grammar, what are the roots. तत्र कोऽपि सन्देहः अस्ति चेत् मां पृच्छन्तु निस्सङ्कोचत्वेन, अहम् अवश्यं वदिष्यामि। अग्रे इदानीम् अहं तावत्पर्यन्तं न पृच्छामि। यदि भवन्तः सर्वे अङ्गीकुर्वन्ति चेत् केवलं किं सिम्प्ली वी विल रीड द सेंटेंसेस। ओके, अग्रे कः पठति? आं पठामि। हाँ, पठतु। दुर्योधनः
हाँ आचार्य पश्यैतां पाण्डुपुत्राणां चमूम्। ओके नो एष न अत्र पश्यैतां कोष्ठके पश्यैतां पश्य एतां वृद्धिसन्धिः अस्ति। अस्ति वा? कः सन्धिः? वृद्धिसन्धिः। वृद्धिसन्धिः। हाँ न अस्माकं पश्य किम् एताम्। उद्दिष्टं किमस्ति, यदा वयम् अग्रे चतुर्थसोपाने अथवा गीताप्रवेशस्य द्वितीयभागे साक्षात् गीतां पठिष्यामः, तस्मिन् समये वयं सन्धिविच्छेदं कृत्वा तस्य कः सन्धिः, कानि पदानि, तत्सर्वं कर्तुं शक्ष्यामः इति अस्माकम् उद्दिष्टमस्ति। एतत् प्रथमं सोपानं तस्य सन्धिविच्छेदस्य। अत्र लिखितमस्ति पश्य एतां वृद्धिसन्धिः। भवन्तः इदानीं पठितवन्तः, तर्हि उत्तमम्। आचार्य अयोग ए भवति इत्युक्ते ऐ भवति। तद् अहं लिखितवान् खलु। आम्। पाण्डुपुत्राणाम् इति षष्ठी बहुवचन। आम् सत्यम्। इदानीं चर्चा मास्तु तत् विषये। केवलं भवन्तः यदा पठन्ति स्वस्य मनसि चिन्तयन्तु, एषः शब्दः कः, सुबन्तमस्ति अथवा तिङन्तमस्ति अथवा अव्ययमस्ति। सुबन्तमस्ति चेत् किं प्रातिपदिकं, का च विभक्ति, किं वचनं। तिङन्तमस्ति चेत् कः धातुः परस्मैपदी अस्ति अथवा आत्मनेपदी अस्ति, कः लकारः, कः पुरुषः, किं वचनम्, एतत् सर्वे मनसि चिन्तयन्तु। अव्ययमस्ति चेत् उत्तमं। तर्हि किं कोऽपि सन्देहः अस्ति चेत् अहं यथा उक्तवान् निस्सङ्कोचत्वेन पृच्छन्तु, तत्र कोऽपि क्लेशः नास्ति। अग्रे एषा महती चमूः। अत्र समासः अपि अस्ति महोदय। किं? हाँ वदतु। पाण्डोः पुत्रः पाण्डुपुत्रः। पाण्डुपुत्राणां तत्र सन्देहः कः? सन्धिः अस्ति, समासः अस्ति। पाण्डोः पुत्रः पाण्डुपुत्रः। सन्धि नास्ति अत्र, समासः अपि अस्ति। समासः अस्ति। पाण्डोः पुत्राः पाण्डुपुत्राः। पाण्डोः षष्ठी, यथा भानु शब्दस्य भानोः अथवा गुरु शब्दस्य षष्ठी गुरोः, तद्वत् पाण्डु शब्दस्य षष्ठी विभक्ति पाण्डोः। पाण्डोः पुत्राः पाण्डुपुत्राः, तेषां पाण्डुपुत्राणां षष्ठी विभक्ति बहुवचनं। पाण्डुपुत्राणां चमूं पश्य चमूम् इति केवलं चमूं पश्य, चमू शब्दस्य द्वितीया विभक्ति। चमू शब्दः तस्य किं प्रातिपदिकं एंड लिङ्गं वगैरह? स्त्रीलिंग अस्ति वा? चमू स्त्रीलिंग। ऊकारान्त स्त्रीलिंग। ऊकारान्त स्त्रीलिंग शब्दः। उत्तमं। प्रातिपदिकं चमू, लाइक प्रातिपदिकं चमू, लाइक वधू। चमू लाइक वधू, करेक्ट। सो नेक्स्ट अग्रिमं वाक्यमस्ति एषा महती चमू। महती चमूः। हाँ, तत्र सर्वे शब्दाः स्त्रीलिंगी, स्त्रीलिंगपदम्, एकवचनम्। आम् आम्, कः नियमः? एकवचनं। कः नियमः? विशेषण विशेषणविशेषभावः। प्रायः भवन्तः सर्वे श्रुतवन्तः स्यात्। यल्लिङ्गं यद्वचनं याच विभक्ति विशेषणं तल्लिङ्गं सा च विशेषणस्य अस्तु। अग्रे अग्रे किम् अस्ति? भीष्माभिरक्षितम् अस्माकं बलम् अपर्याप्तम् अस्ति। भीष्माभिरक्षितं त्वेतेषाम्, अत्र कः सन्धिः?
तु एतेषां यण् सन्धि यण् संधि उकारस्य वकारः भवति तु एतेषां बलं पर्याप्तं यथा भागम् अवस्थितः भवन्तः भीष्मम् एव अभिरक्षन्तु। अत्र कः संधिः? सवर्णदीर्घसन्धि सवर्णदीर्घः। अकारस्य अकारे परे आकारः। अग्रे कः पठति? अहं पठामि महोदय। जयलक्ष्मी। सञ्जयः भीष्मः दुर्योधनस्य हर्षं सञ्जयनं सिंहनादं भीष्मः प्रथमविभक्ति एकवचनं दुर्योधनस्य षष्ठी विभक्ति हर्षं द्वितीय विभक्ति हर्षं संजनयन् एषः शब्दः कः? संजनयन् शत्रुप्रत्ययः वा? शत्रुप्रत्ययः। उत्तमम्। ओके। सिंहनादं द्वितीय विभक्ति न प्रथमा विभक्ति। सम्यक्। सिंहनादं द्वितीया विभक्ति इति प्रथमा विभक्ति। विनद्योच्चै सन्धि अस्ति वा? सन्धि वदतु। सन्धि अस्ति वा? न विनद्य उच्चैः तत्र विनद्य उच्चैः सन्धि अस्ति। सन्धि अस्ति। गुणसन्धि। उत्तमम्। उच्चैः पदं किमस्ति? अव्ययम् अथवा तृतीया विभक्ति बहुवचनं? तृतीय बहुवचनं। ओके। तृतीय विभक्ति न एतत् तृतीया विभक्ति बहुवचनं भासते, परन्तु एतत् प्रथमा विभक्ति एकवचनम् एव। किमित्युक्ते एतत् प्रातिपदिकमस्ति। क्षम्यताम्, अव्ययमस्ति। उच्चैः दृश्यते तृतीया विभक्ति एकवचनमिति भासते, परन्तु तत् अव्ययमस्ति। उच्चैः नीचैः एतौ द्वौ अव्यय। विनद्य उच्चैः। विनद्य किमस्ति? विनद्य लेबन्तम् अव्ययमपि वा? न लेबन्त अव्ययमेव, परन्तु लेबन्त इत्युक्ते तत्र एतत् किं वि उपसर्गः नद् धातु ल्यप् प्रत्ययः। विनद्य अर्थं जानन्ति वा? न जानामि। न महोदय। नद् धातु इत्युक्ते नादं करोति। साउंडिंग लाइक अ सिंह। विनद्योच्चै तत् शङ्खस्य नादं कृत्वा इति ध्वनि उत्पन्नं सिंहनादं विनद्य सिंह इव नादं कृत्वा इति तस्य अर्थः। ओके। नेक्स्ट पठामि वा? शङ्खम् अधमत् इत्युक्ते तत् शङ्खस्य किं blew the conch. ततः शङ्खाः भैर्यः पणवानकगोमुखाः च सहस्रैवाभ्यहन्यन्त। अत्र सन्धिद्वयमस्ति। पणवानकगोमुखाः
द्वितीया सहसा संधि एव एव अभ्यन्यन्त. ओके सहसा एव अभ्यहन्यन्त. Abhyananda means they started making sounds. Abhihanyanta. शङ्खः भेर्यः भेर्यः किमस्ति? धैर्यः भेरी सौण्ड् भेरी शब्दं something like Drum. a drum, Small Mahodaya. drum. Drum, drum. Drum. Small. So भेरी Small drum. अहं न जानामि. आवाज sound instrument. I'm just imagining, Mahodaya. They used to just भेरी play. सौण्ड् ओन्लि. It was भेरी स्त्रीलिंगी शब्द अस्ति न. भेरी स्त्रीलिंगी शब्द कथं चलति? सौण्ड् I think it is it was in sound. Gita. दीर्घ इकारान्त शब्दः नदीवत् चलति. आम् प्रथमा नदी बहु नद्यौ नद्यः भेरी भेर्यौ धैर्यः धैर्यः प्रथमा बहुवचन. धैर्यः उत्तमं. प्रथम बहुवचनं. सहसा सहसा इज व्हाट? सहसा Suddenly, Immediately. अव्ययम्. Avyayam. the meaning suddenly. अकस्मात् नो सडन्ली. अत्र आङ्ग्लभाषायां sorry, शक्यं क्षम्यताम्. आङ्ग्लभाषायाः प्रयोगं न मास्तु इति. Okay. तत्र संस्कृतेन पर्यायी शब्दः न मनसि आगच्छति चेत् आङ्ग्लभाषेन वक्तुं शक्नुमः. सहसा इत्युक्ते अकस्मात् अभ्यान्यन्त. सः शब्दः तुमुलः सः शब्दः तुमुलः अभवत्. तुमुला बृहत् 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 शब्दः अभवत्. ततः कृष्णः अर्जुनः अन्ये पाण्डवाः सैनिकाः च पृथक् पृथक् शङ्खान् अधमन्. तदा अर्जुनः ऋषिकेशम् इदं वाक्यम् अब्रवीत्. अग्रे कः पठति? अब्रवीत्. बहु प्रसिद्ध वाक्यं महोदय. अर्जुनः उभयोः सेनयोः मध्ये रथं स्थापय मे अच्युत. अत्र मे अच्युत अत्र संधि अस्ति. कः संधिः? पूर्वरूपसन्धिः. पूर्वरूपसन्धिः. अहं पाठितवान्. तत्र नोट्स् अपि प्रेषितवान् टिप्पणीं. मे इति किं तस्य अस्मत् शब्द. अस्मत् शब्द. अस्मत् शब्दस्य मम मे अवयवः. षष्ठी प्रथमा. षष्ठी विभक्ति एकवचनं. मम मे आवयोः नौ अस्माकं नः. उत्तमम्. सेनयोः उभयोः मध्ये रथं स्थापय मे अच्युत. अस्माकं न. अग्रे कः पठति? अहं पठामि. पठतु. सञ्जयः ऋषिकेशः सेनयोः उभयोः मध्ये रथोत्तमं स्थापयित्वा उवाच पार्थ पश्य एतान् समवेतान् कुरून् इति. पार्थः स्वबान्धवान् स्थितान् तत्र अपश्यत्. कृपया परया आविष्टः सः विषीदन् इदम् अब्रवीत्. उत्तमम्. अत्र कृपया इति किम्? तस्य तृतीया विभक्ति मूलशब्दः प्रातिपदिकं किम्? कृपा. कृपया अस्य एतत् विशेष्यमस्ति. कृपा स्त्रीलिङ्गम्. उत्तमं. स्त्रीलिङ्गम्. परन्तु कृपया इति विशेष्यमस्ति. विशेषणं किमस्ति? परया. परया कृपया आविष्टः. परया इत्युक्ते बहु महत्या कृपया आविष्टः इत्युक्ते
सम्मिलितः। हाँ, संवृत्तः। कृपया परयाविष्टा सः विषिदन् शत्रन्दं प्रातिपदिकं दुःखं कुर्वन् इति। इदम् अब्रवीत्। अग्रे कः पठति? अहं पठामि महोदय। अर्जुनः हे कृष्ण अहं किञ्चित् उच्चैः पठतु भगिनि। हे कृष्ण न श्रूयते। एकनिमिषं महोदय। तत् भवत्याः श्रूयते वा? दूरवाणीं मुखस्य समीपे स्थापयतु। आमां महोदय। इदानीं श्रूयते। हे अर्जुनः हे कृष्ण अहं दृष्ट्वेवं दृष्ट्वा इमं स्वजनं न शक्नोमि अवस्थातुम्। अत्र एते एकक्षणम्। अत्र दृष्ट्वा इमम्, अत्र कः सन्धिः? गुणसन्धिः। अनन्तरं शक्नोम्यवस्थातुं यणसन्धि। शक्नोमि अवस्थातुं पृच्छतु महोदय। न अस्तु। अग्रे भगिनी पठतु। एते सर्वे मम गुरवः बान्धवाश्च सन्ति। अत्र बान्धवाश्च, एकक्षणं, बान्धवाश्च अत्रापि विसर्गसन्धि अस्ति। विसर्गस्य शकारः भवति। तद् अग्रे पठिष्यामः। केवलं मनसि स्थापयन्तु। एते सर्वे मम गुरवः बान्धवाश्च सन्ति। अग्रे एतैः सह युद्धं न कर्तव्यम्। यद्यपि क्षम्यताम्। एतस्य किं व्याकरणं किं? सः युक्ते तृतीया विभक्तिः। किम्? शब्दस्य तृतीया विभक्ति। तृतीया विभक्ति बहुवचनं। एतैः। तृतीया विभक्ति किमर्थम्? सः उपयोगं कृतं कर्मणि सः शब्दः अस्ति। उपपदविभक्ति अस्ति, न तु कारकविभक्ति। एतैः सह युद्धं न कर्तव्यम्। अग्रे यद्यपि एते कुलक्षये कृतं दोषं न पश्यन्ति तथापि अस्माभिः स्वयं तु अयं दोषः न करणीयः। कुलक्षये सति सनातनाः कुलधर्माः प्रणश्यन्ति। क्षम्यताम्। कुलक्षये सति इति भवन्तः जानन्ति किमस्ति? सतिसप्तमी मीन्स् यदा कुलक्षयः भवति अस् धातु, तदा किं भवति? कुलधर्मः प्रणश्यन्ति। अग्रे धर्मे नष्टे, अत्रापि सति सप्तमी। धर्मे नष्टे सति कृत्स्नं कुलम् अधर्मः अभिभवति उत। अभिभवति मीन्स डिफीट्स। संभवति। संभवति is different. Abhibhavati is different. Abhibhavati means it defeats. Adharma abhibhavati. Okay. उता युक्त्युक्ते किम? उता means or in English. अथवा उत्तमं. Very good. I forgot. Uta means athava.
But here it is not athava. I am sorry. Uta is just an avyaya to fill the gap. That's all. Padapurnartham. There are some avyayas in Sanskrit. तेषाम् उपयोगः केवलं श्लोकस्य पादपूर्णार्थं, तत्र कोऽपि अर्थः नास्ति. एतत् तथा अस्ति. महोदय प्रणश्यन्ति इत्युक्ते किं? प्रणश्यन्ति प्रणश्यन्ति प्र उपसर्गः नश्यन्ति, नश् धातु मीन्स् गेट् डिस्ट्रॉयड. तेषां नाशः भवति. कुलधर्मः प्रणश्यन्ति इत्युक्ते कुलधर्माणां नाशः भवति. नश् धातु नश्यति, नश्यतः, नश्यन्ति, प्रणश्यति, प्र उपसर्गः. अत्र एकम् अग्रे वयं कस्मिन् पाठे एकम् अहं दृष्ट्वा वदामि. पंचमे पाठे अस्माकम् अत्र अस्ति णत्वमिति. नश्यन्ति, प्रनश्यन्ति, प्रणश्यन्ति. यथा रामः रामेण रामाभ्यां रामैः, तत्र किं तृतीय विभक्ति न रामेण, परन्तु रामेण न भवति, रामेण भवति. तथैव प्रनश्यन्ति न भवति, प्रणश्यन्ति न. णत्वं तत् कथं भवति, कुत्र भवति, तत् सर्वम् अग्रे पठिष्यामः. रेफा अस्ति अग्रे पठिष्यामः अग्रे. कुलधर्मः प्रणश्यन्ति. धर्मे नष्टे सति कृत्स्नं कुलम् अधर्मः अभिभवति उत. अग्रे अग्रे कः पठति? अहं पठामि महोदय. पठतु किञ्चित् उच्चैः. संजयः विश्वास महोदय किञ्चित् उच्चैः. कः पठति? पाण्डु महोदय अथवा पाण्डुरङ्ग महोदय? पाण्डुरङ्ग महोदय किञ्चित् उच्चैः वदतु. एवम् उक्ता अर्जुनः रथोपस्य उपाविशत्. तदा कृपया अविष्टम् अर्जुनं मधुसूदनः इदं वाक्यम् उवाच. उत्तमं. स्थगयतु. भवतः शब्दः बहु न्यूनः अस्ति, न श्रूयते. परन्तु अहं तु श्रुतवान्, अन्ये श्रुतवन्तः वा अहं न जानामि. श्रुतं महोदय. हा अस्तु. अत्र एवम् उक्त्वा अर्जुन, अत्र कः सन्धिः? उक्त्वा अर्जुनः सवर्णदीर्घः कृपया आविष्टम्. तदपि सवर्णदीर्घः. अत्रापि सवर्णदीर्घः. अर्जुनं मधुसूदन इदं वाक्यम् उवाच. अग्रे अग्रे कः पठति? अहं पठामि महोदय. हाँ पठतु. कृष्णः अर्जुन कुतः त्वाम् इदं कश्मलं समुपस्थितं पार्थ क्लेप्यं मां प्राप्नुहि नैतत्. प्राप्नुहि इति शब्दस्य किं व्याकरणं? प्राप्नोति means to get. Don't be coward now. न अत्र एतं तिङन्तं वा सुबन्तं वा? तिङन्तं प्राप्नोति. तिङन्तं. तर्हि धातु कः, लकारः कः, पुरुषः, वचनम्? आप धातु अस्ति वा? आप धातु अस्ति महोदय. हाँ अग्रे प्र उपसर्ग आप धातु एकवचनम्. लकारः लोट लकार. आप धातु लोट लकारः, प्र उपसर्गः, मध्यमपुरुष एकवचनम्. भवन्तः सर्वे तत् जानन्ति. अस्य आङ्ग्लेन कः अर्थः भवति? डोंट डू दिस एंड डोंट गेट. बट वी शुड बी एबल टू
टेल द ग्रामर इट इज तिङन्नं वा सुबन्धं वा तिङन्नम् अस्ति चेत् कः धातु उपसर्गः कः लकारः कः पुरुषः कः वचनं किम् एतत् प्राप्नोहि मा प्राप्नोहि मा इति यदा वयं मा इति शब्दस्य उपयोगः भवति तत्र नेगेटिव् तत्र निषेधार्थं मा प्राप्नोहि शान्ति मन्त्रे अस्ति सत्यम् अग्रे पठतु महोदय पूर्ववाक्ये रथोपस्थ उपाविशत् प्रकृतिभाव सन्धि अस्ति प्रकृतिभाव वैकल्पिक अयादि सन्धि यम् पाठितवान् रथोपस्थे अस्य एकारस्य अय भवति अनन्तरं यकारस्य लोपः भवति केवलं रथोपस्थ इति तत्र अवशिष्यते वैकल्पिक संधि वैकल्पिक अयादि संधि अस्ति अहं तत्र टिप्पणी मध्ये लिखितवान् अपि अग्रे पठतु विश्वनाथ महोदय नैतत् न एतत् वृद्धि संधि त्वय्युपपद्यते तत्र कः सन्धि त्वयि उपपद्यते इकारस्य यकारः यणसन्धि त्वयि उपपद्यते अग्रे परन्तप क्षुद्रं हृदय दौर्बल्य त्वक्त्वे तिष्ठ त्यक्त्वोत्तिष्ठ त्यक्त्वा उत्तिष्ठ त्यक्त्वा इति त्वान्तपदं त्यज धातु त्वान्त अव्ययम् उत्तिष्ठ अगेन उत् उपसर्गः स्था धातु लोट लकारः मध्यम पुरुष एकवचन उत्तिष्ठ This is उत्तिष्ठ त्यक्त्वा उत्तिष्ठ तावदेव अग्रे अग्रे कः पठति गुणसन्धि गुणसन्धि उत्तमम् अग्रे कः पठति अर्जुनः अहं पठामि महोदय पठतु अर्जुनः मधुसूदन अहं भीष्मं द्रोणं च कथम् इषुभिः प्रतियोत्स्यामि इषुभिः एकक्षाम् इषुभिः इति किं पदम् इषु शब्दस्य तृतीया विभक्ति बहुवचन बाणैः उत्तमम् इषुभिः बाणैः कथं प्रतियोत्स्यामि हाउ डू आई फाइट विथ देम प्रतियोत्स्यामि इदानीम् अत्र धातुकः लकारः युद्ध धातु युद्ध धातु लृट् लकारः लृट् लकारः उत्तमं प्रति उपसर्गः प्रति उपसर्गः वचनं पुरुषः उत्तमपुरुष एकवचन उत्तमम् उत्तमपुरुष एकवचनम् इषुभिः कथं प्रतियोत्स्यामि द्वाविमौ तत्र अयादि सन्धि अस्ति द्वाविमौ भवति पूजार्ह वरिसूदन पूजार्हौ सूदन अत्रापि अयादि सन्धि उत्तमम् गुरून् अहत्वा भैक्ष्यं भोक्तुं यत् इष्यते तद् अपीह अत्र लोके श्रेयः श्रेयः इति किम् अस्य पदस्य अर्थः तस्य परिचयः श्रेयः प्रातिपदिकं किं नपुंसकलिङ्गं वा
नपुंसकलिङ्गि शब्दः सकारान्त नपुंसकलिङ्गं श्रेयस् प्रथमाविभक्ति नपुंसकलिङ्गि शब्दः तत्र प्रथमविभक्तौ तस्य श्रेयः एकवचन श्रेयांसि इति रूपाणि भवन्ति। तद् श्रेयः। अग्रे अग्रे कः पठति? अन्तिमं परिच्छेदः, अन्तिमः परिच्छेदः। अस्तु, अहमेव पठामि। भो अर्जुन, त्वम् अशोचान् अन्वशोचः, अनु अशोचः। अशोचः इति लङ्लकार शुच धातु लङ्लकारः मध्यमपुरुष एकवचन अशोचः। अनु अनु उपसर्गः अनु अशोचः। अहं पूर्वं यत् पीठिका लिखितवान् पीठिकां प्रेषितवान् खलु, तत्र अस्ति संधि कदा करणीया संहिता एकपदे नित्या नित्या धातु उपसर्गयोः। तत्र अस्ति, पठन्तु एकवारम्। अत्र अस्य उदाहरणमस्ति। अनु उपसर्गः अशोचः धातुरूपम्, अत्र संधि अवश्यः करणीयः। त्वम् अशोचान् अन्वशोचः। वस्तुतः एनम् आत्मानं शस्त्राणि न छिन्नन्ति, पावकः न दहति, न क्लेदयन्त्यापः, क्लेदयन्ति आपः। आपः एषः शब्दः नित्य बहुवचनान्त, परन्तु तस्य स्त्रीलिङ्गि शब्दः अप् शब्दः नित्य बहुवचनान्त स्त्रीलिङ्गि शब्दः। अस्य अर्थः जलं तावदेव, परन्तु मूलशब्दः बहुवचनान्त अस्ति इति कारणात् क्लेदयन्ति इति बहुवचनान्तरूपमस्ति धातोः। परन्तु तस्य जलं न क्लेदयति। मारुतः च न शोषयति। यः मानवः आत्मतृप्तः त्वात्मरतिः तु आत्मरतिः आत्मनि एव सन्तुष्टः भवति, स एतत् जानाति। अतः एव पंडिताः न अनुशोचन्ति। अत्र नानुशोचन्ति विभज्य न अनुशोचन्ति। तस्मात् त्वं धीरो भव। अत्रापि विसर्गसन्धिः अस्ति। धीरः भव, धीरो भव। युद्धं च कुरु। न एषः पाठः समाप्तः। यत्र यत्र सन्धिः अस्ति बहुषु स्थलेषु तत्र कोष्ठके ग्रन्थकारेण अस्माकं पुस्तकस्य लेखकेन तत्र सन्धि विभज्य सन्धि दत्तः अस्ति, विग्रहपदानि। इदानीम् अभ्यासः भवन्तः कुर्वन्ति अथवा वर्गे एव करणीयः? अभ्यासः महोदय, यदि सन्देहः अस्ति चेत् पृच्छामः। अस्तु, तर्हि सर्वे वयं कुर्मः। भवन्तः कुर्वन्तु गृहे। यदि कोऽपि सन्देहः अस्ति चेत् निस्सङ्कोचत्वेन पृच्छन्तु, अहं पाठयिष्यामि। तर्हि अस्माकं द्वितीयः पाठः समाप्तः। अभ्यासं सर्वे गृहे कुर्वन्तु। आगामि सप्ताहे अस्माकं व्यञ्जनसन्धिः आरप्स्यते। मया सर्वं पाठितमेतत्। टिप्पणीम् अपि अहं प्रेषितवान्। कृपया सर्वे एकवारं तत्सर्वं पश्यन्तु। अस्तु? आं महोदय। इदानीं कोऽपि सन्देहः अस्ति चेत् पृच्छन्तु। सन्धिविषये, स्वरसन्धिविषये। एका सूचना। चन्द्रा भगिनी एकं सूचितवती। तत्र किं सवर्णदीर्घसन्धिमध्ये उकारः प्लस् उकारः सा सूचितवती। अहं दर्शयामि। मम टिप्पणी मध्ये तो अहं लिखितवान्
सर्वे अपि तत्र तथैव लिखन्तु। सा सूचितवती, अहं सूचितवान्, अहं सर्वान् वदिष्यामि इति। सवर्णदीर्घ, एतत् गुणसन्धिवृद्धिसंज्ञा तत् पूर्वं सवर्णदीर्घः। अत्र पश्यतु, अत्र अस्ति ह्रस्व उकारः प्लस् दीर्घ उकारः। अत्र परिणामः अस्ति दीर्घ उकारः। सा सूचितवती सुष्ठु ऊचुः। ऊचुः इति लिट्लकारस्य प्रथमपुरुषस्य बहुवचनं वच धातोः। सुष्ठु ऊचु, सुष्ठु अव्ययं, सुष्ठु इत्युक्ते समीचीनम्, ऊचुः ते सुष्ठु ऊचुः, तत्र सुष्ठूचुः। चन्द्रा भगिनी सूचितवती सर्वे सर्वे तत्र टिप्पणी यदि अस्ति चेत् अत्र लिखन्तु स्वस्य हस्तेन। अस्तु। अरे बाबा, ये दिस गड़बड़। So Mahoday, that should be sushtuchuhu or sushtuchuhu. किम? एकवारं पुनः। Yeah. So the final word should be sushtuchuhu or sushtuchuhu. क्षम्यताम्, अत्र सु ह्रस्वः भवेत्। Raswaha, stu is dirgha, right? हाँ, सु ह्रस्वः, ष्टु दीर्घः, सुष्ठूचुः। Sushtuchuhu, correct. हाँ? Yeah. अहमपि दोषं करोमि यदा कदा। No, Mahoday. न, चिन्ता मास्तु। But like, is my understanding correct? Because I'm not getting to Sandhis that much. न न न, भवान् सम्यक् एव वदति। I left Sandhis almost in my high school. हाँ, very good. I appreciate. ओके, अस्तु। धन्यवादः। अन्यः कोऽपि संशयः अस्ति वा कस्यापि? नास्ति चेत् अहं शान्तिमन्त्रं वदामि, अनन्तरं Mahoday, just what does Urmi means in 12th one? Urmi is किम् आङ्ग्लभाषायां वदति वेव्। Waves. किरणे। हाँ? किरण। किरण। No, waves. पश्यामि। ओके। Waves or waves? उषावेशः। घाटयति। अस्तु। कोशान्वेषः। It is waves, taranga, pravaha. अतो न उद्घाट्यते, न जानामि किमर्थम्। इदानीम् आगच्छति। न विलम्बः भवति। अशुद्धं उक्तवती महोदय। तरंग एव। हाँ, तरंग एव, वेव्। अस्तु, तर्हि स्थगयामः। अत्र अस्ति, पश्यतु। ऊर्मी पुल्लिङ्गः अपि अस्ति, स्त्रीलिङ्गः
तरङ्ग अपि अस्ति तरङ्ग। परन्तु मा पृच्छन्तु मां वधू ऊर्मि इत्यस्य कः अर्थः, अहं न जानामि। अस्तु तर्हि Urmi means ladies wearing the finger. न न किञ्चित् उच्चैः वदतु। कालुङ्गर in Kannada कालुङ्गर उच्यते। अंकी किं वदामि अहं न जानामि। पाद ऊर्मि means कालुङ्गर उङ्गुर। Oh, but what about Vadhu? Vadhu means she is wearing urmi, kalungara. Oh, acha acha, हाँ. Okay. Touring. अस्तु. Some पादस्य आभरणम् इति सः वदति, अहं तु न जानामि। अस्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शान्तिः। धन्यवादः। धन्यवादः महोदय। धन्यवादः महोदय। राम राम महोदय।